ॐ श्री महालक्ष्म्यै नमः। अथ सिद्धलक्ष्मी स्तोत्रम्। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूल पद्मचक्र गदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरीं देवीं ध्यायेद बालकुमारिकाम्। ओङ्कारं लक्ष्मीरूपं तु विष्णुं हृदयमव्ययम् विष्णुमानन्दं व्यक्तं ह्रीङ्कारं बीजरूपिणीम् क्लीं अमृतानन्दनीं भद्रां सत्यानन्ददायिनीं श्रीं दैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजः प्रकाशिनीं देवीं वरदां शुभकारिणीं ब्राह्मीं च वैष्णवीं रौद्रीं कालिकारूपशोभिनीम्। अकारे लक्ष्मीरूपं तु ऊकारे विष्णुमव्ययम् मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते सूर्यकोटिप्रतिकाशं चन्द्रकोटिसमप्रभम् तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपं व्यवस्थितम्। ओङ्कारं परमानन्दं सदैव सुखसुन्दरी सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। प्रथमं त्र्यम्बका गौरी द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव अष्टमं हरिवल्लभा नवमी खड्गनी प्रोक्ता दशमं चैव देविका एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी। एतत्स्तोत्रवरं देव्या ये पठन्ति सदा नराः सर्वापद्भयो विमुच्यन्ते नात्र कार्या विचारणा। एकमासं द्विमासं च त्रिमासं माञ्चतुष्टयम् पञ्चमासं च षण्मासं त्रिकालं यः सदा पठेत् ब्राह्मणः क्लेशितो दुःखी दारिद्र्यमपीडितः जन्मान्तरसहस्रोत्थैः मुच्यते सर्वकिल्बिषैः दरिद्रो लभते लक्ष्मीं पुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वहिनी चौरभयेषु च शाकिनी भूतवेताल सर्पव्याघ्रनिपातनी राजद्वारे सभास्थाने कारागृहनिबन्धने। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् अस्तुवन्तु ब्राह्मणं नित्यं दारिद्र्यं न च बाधते सर्वपापहरा लक्ष्मीः सर्वसिद्धिप्रदायिनी। इति श्रीब्रह्मपुराणे ईश्वरविष्णुः संवादे श्रीसिद्धलक्ष्मी स्तोत्रं सम्पूर्णम्।